ओम श्री सुदर्शन चक्राय नमः। आज आप सुदर्शन चक्र का सातवां मंत्र श्रवण करने जा रहे हैं और यह चलाई गई विद्या और शत्रु नाश के लिए विशेष जाना जाता है। किसी व्यक्ति को ऐसा लगता है कि उसका पड़ोसी, मित्र या शत्रु उसके ऊपर बार बार किसी तंत्र विद्या का, जादू टोना का, मरण मूठ जैसे तंत्रों का या और कोई तंत्र बाधा आपके ऊपर प्रयोग कर रहा है, तो आपको इस मंत्र का आज ही से श्रवण करना शुरू कर देना चाहिए, क्योंकि इस मंत्र को लगातार श्रवण करते रहने से हमारे शरीर के ऊपर व्याप्त बेकार प्रकार की विद्याएं, बुरी बाधाएं, तंत्र मंत्र, जादू टोना का जो असर होता है, यह मंत्र उन सभी प्रकार की बाधाओं का असर खत्म करने के लिए बहुत सक्षम मंत्र माना जाता है। आपने सुना होगा कि सुदर्शन चक्र मंत्र अधिकतर शत्रुनाश के लिए और शत्रु की विद्या नाश करने के लिए जाने जाते हैं। उसी श्रेणी में इस मंत्र की भी गिनती आती है। यह सभी प्रकार के शत्रुओं का शमन करता है। यदि आपको लगता है कि आपका शत्रु बार बार आपको परेशान कर रहा है, इस मंत्र को आप श्रवण करते हुए याद कर लीजिए और इस मंत्र का नित्य जापन शुरू कर दीजिए। आप देखेंगे कि आप डेली ज्यादा जाप ना करिए, सिर्फ 11 बार जापन करना शुरू कर दीजिए। ऐसा आप डेली यदि करने लगते हैं तो आपके शत्रु का नुकसान होना या शत्रु का विनाश होना किसी न किसी तरह से शुरू हो जाएगा, बजाय कोई भी हो। लेकिन यदि आप मंत्र पढ़ते हैं और आपका शत्रु वाकई आपको नुकसान पहुंचाने के बारे में सोच रहा है, तभी उसका नुकसान होगा। आप सोचेंगे कि वो मेरा शत्रु है, वो आपके खिलाफ कुछ सोच भी नहीं रहा है, और आप किसी मंत्र का प्रयोग करेंगे या सुदर्शन चक्र का प्रयोग करेंगे तो सुदर्शन चक्र का मतलब होता है जब सामने से कोई लड़ने के लिए तैयार हो तभी यह असर करता है। सामने वाला यदि आपका बुरा सोच रहा है तभी यह मंत्र उसके ऊपर जाके अटैक करेगा, नहीं तो नहीं करेगा। तो इस बात का आपको ध्यान देना है। लेकिन आप डेली इस मंत्र का यदि जापन करते हैं तो यह मंत्र अपने आप ही सिद्ध हो जाता है, क्योंकि उसे अनुष्ठान करके सिद्ध करने की आवश्यकता नहीं है। बस नित्य से 11 से 21 बार आप जापन करना शुरू कर दीजिए, यह मंत्र अपने आप ही सिद्ध हो जाता है। जब भी कोई व्यक्ति या कोई शत्रु आपके ऊपर बुरा प्रभाव कर डालने की कोशिश करता है, बुरी बाधा चलाने का प्रयास करता है, तो यह चक्र उस समय एक्टिव हो जाता है और यह शत्रु के ऊपर फिर असर करने लगता है। तो इस प्रकार इस मंत्र के असर होते हैं। अब इसके अलावा नकारात्मक ऊर्जा का प्रवाह आपके घर में ज्यादा है, शरीर में ज्यादा है, या कोई बुरी बाधा आपके शरीर में वास कर रही है, तो आपको इस मंत्र का कम से कम देखिए 5 मिनट श्रवण करना चाहिए। ऐसा करने से सारी नकारात्मक शक्तियां आपसे दूर रहेंगी, क्योंकि नकारात्मक शक्तियां भी आपके शत्रु ही होते हैं और सुदर्शन चक्र शत्रु नाश के लिए जाना जाता है, हमने पहले भी आपको बताया है। इस मंत्र को श्रवण करने का एक तरीका है, आप श्रवण करिए और इस मंत्र को श्रवण करते करते याद करिए, कंठस्थ करने की कोशिश करिए, और जब कंठस्थ हो जाए तो डेली स्नान करिए सुबह सुबह, जितने समय भी आप करते हो, और उसके तत्काल बाद इसका 11 से 21 बार जाप कर दीजिए, बस हो गया। सिर्फ आपको नित्य क्रिया में यही करना है। लगातार जब आप ऐसा करते रहेंगे तो यह मंत्र असर दिखाना शुरू कर देगा। और सुदर्शन चक्र दुनिया की ऐसी कोई बाधा नहीं है जिसका यह काटन न कर पाए, तो आप निश्चिंत रहिएगा। बड़ी से बड़ी कोई बाधा यदि होगी, आप अपनी बाधा का भी हरण कर सकते हैं, और जब यह मंत्र आपको सिद्ध हो जाएगा तो आप दूसरे की बाधा का भी हरण कर सकते हैं। लेकिन यदि कोई संकट में है, विशेष संकट में है, और आप चाहते हैं कि उसकी हम मदद कर दें, तो आप इस मंत्र के जरिए उसको झाड़ा लगा सकते हैं। यदि आपको लगता है कि उसके ऊपर नकारात्मक ऊर्जा या भूत बाधा का प्रभाव है, तो इस मंत्र को बिना सिद्ध किए हुए भी 11 बार आप पढ़िए और मोर पंख से उसके ऊपर झाड़ा लगा दीजिए। ऐसा करने से उसके शरीर को तत्काल राहत मिलेगी और उसकी बुरी शक्तियां उसका शरीर छोड़ देंगी। वो परोपकार की भावना के अंतर्गत आता है। लेकिन फिर भी आपको यदि ये मंत्र असर कर जाए तब भी इस मंत्र का सिद्धिकरण नहीं छोड़ना चाहिए। सिद्धिकरण का सीधा फार्मूला यही है कि नित्य आपको इसको श्रवण करना है और नित्य इस मंत्र का आपको जाप करना है। कम से कम 11 बार 21 बार तक करते रहिए, यह मंत्र अपने आप ही कुछ ही दिनों में सिद्ध हो जाएगा। लीजिए, लगातार इस मंत्र को श्रवण करिए और अपने कष्टों का हरण करिए। हाँ, अब जब मंत्र आप श्रवण करेंगे तो कुछ शब्द ऐसे होंगे जो आपको समझ में नहीं आएंगे, या हो सकता है कि हमने बोला हो, हमने तो सही बोला हो, लेकिन उसका सुर गलत आपको सुनाई दे रहा हो, या हो सकता है हमारा सुर गलत हो गया हो। तो ऐसे के लिए यह मंत्र आप डिस्क्रिप्शन में तत्काल लिखेंगे, आप डिस्क्रिप्शन में चेक करिएगा और इस मंत्र को शुद्ध तरीके से याद करिएगा, शुद्ध तरीके से जाप करने की कोशिश करिएगा, ठीक है। चलिए सुनते रहिए और अपने कष्टों का हरण करिए। भीम सुदर्शन चक्र राज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिन्दी भिन्दी घोट घोट सु घोट घोट तरतान छटान छटः प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूर कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय ओम राम राम ह्रीं रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्र राज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लृंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम राम ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षशूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम भीम सुदर्शन चक्र राज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छटान छटः प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूर कुक्षशूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय ओम राम राम ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्र राज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लृंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं। सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटो दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छट तान छटः प्रच्छट प्रच्छट कह कह कु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटो दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छट तान छटः प्रच्छट प्रच्छट कह कह कु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम। ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम राम ह्रीं ओम ह्रूं हों छां छः ओम छैं सर्वमा रक्षम सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहक ज्वरः द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलय निर्मूलय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हों छां छः ओम छैं सर्वमा रक्षम सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन। भक्षय भक्ष्य एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वर उपज्वर शीत ज्वर पक्ष ज्वर मास ज्वर संवत सरिक ज्वर सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम राम राम ह्रीं रोम होम फट दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्र राज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम राम ह्रीं ओम ह्रूं हों छां छः ओम छैं सर्वमा रक्षम सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल मुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्र राज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम राम राम ह्रीं रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्र राज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम राम ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल मुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटौ दह दह हन हन भीषय भीषय स्वाहा। ओम भीम सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तर तान छट प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूर कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम राम राम ह्रीं रोम हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तर तान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लृंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम राम ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटौ दह दह हन हन भीषय भीषय स्वाहा। ओम भीम सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तर तान छटः प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूर कुक्ष शूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम राम राम ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तर तान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लृंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छटान छटः प्रच्छट प्रच्छट कह कह कु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छटः प्रच्छट प्रच्छट कह कह कु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम। ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम राम ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षम सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल मुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुहु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहक ज्वरः द्वाहक ज्वर त्राहक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षम सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल मुक्षसूला पार्श्वसूल परिवार शूला सर्व शूलानि निर्मूलाय निर्मूलाय ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुहु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महाउग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धाम धाम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फटौ दह दह हन हन भीषय भीषय स्वाहा। ओम भीम सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिन्दी भिन्दी घोट घोट सु घोट घोट तर तांछट प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श शूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तर तान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम भीम सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सु घोट घोट तर तांछटः प्रच्छट प्रच्छट कह कह को लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ओम ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा संवत्सरिक ज्वरा सर्व ज्वर गंध ज्वर अक्षसूल कुक्ष शूला पार्श्वशूल परिवार शूला सर्व शूलानि निर्मूलय निर्मूलय। ओम ह्रां ह्रां ह्रीं ह्रों हुं फट दह दह हन हन भीषय भीषय स्वाहा। ओम श्री सुदर्शनाय नमः। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तर तांछटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा रंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ओम ह्रां ह्रीं ओम ह्रूं हुं छां छः ओम छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहक ज्वरा द्वाहक ज्वर त्राहक ज्वर चतुर्थक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटो दह दह हन हन भीषय भीषय स्वाहा। ओम ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिन्दी भिन्दी घोट घोट सु घोट घोट तरतान छटान छटः प्रच्छट प्रच्छट कह कह कुकु लम लहा लम लहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर होमन भक्षय भक्ष्या एकाहिक ज्वरः द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मत सरिक ज्वरा सर्व ज्वर द्वंद्व ज्वर अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलय निर्मूलय। ॐ ह्रां ह्रां ह्रीं ह्रूं हुं फट दह दह हन हन भीषय भीषय स्वाहा। ॐ श्री सुदर्शनाय नमः। ॐ ह्रीं सुदर्शन चक्रराज महाज्वल महावीर महा उग्र महाभीम महापराक्रम ज्वल ज्वल प्रज्वल प्रज्वल स्थिर स्थिर प्रस्फुर प्रस्फुर धम धम भिंदी भिंदी घोट घोट सुघोट घोट तरतान छटः प्रक्षट प्रक्षट कह कह कुह कुह लम लहा लृंग रहा बम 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 मधुत्तम मधुत्तम आहा आहा हाराम हारामम। ॐ ह्रां ह्रीं ॐ ह्रूं हुं छां छः ॐ छैं सर्वमा रक्षं सर्वशत्रून् ग्रासय ग्रास्या भक्षय भक्ष्या खादय। ॐ ह्रीं परमंत्र परयंत्र परतंत्र परगुप्त विद्या पर सर्व विद्या पर शक्ति पर हौमन भक्षय भक्ष्या एकाहिक ज्वरा द्वाहिक ज्वर त्राहिक ज्वर चतुर्थिक ज्वरा उपज्वर शीत ज्वर पक्ष ज्वरा मास ज्वरा सम्मद सरिक ज्वरा सर्व ज्वरा द्वंद्व ज्वरा अक्षसूल कुक्षसूला पार्श्वसूल परिवार सूला सर्व सूलानि निर्मूलाय निर्मूलाय। ओम ह्रां ह्रां ह्रीं ह्रूं हुं फटो दह दह हन हन भीषय भीषय स्वाहा।